ఓం నమో వెంకటేశాయ. శ్రీవారి కళ్యాణోత్సవంలో పాల్గొన్న భక్తులందరూ కూడా సంకల్పం చెప్పుకోవాల్సింది. నేను చెప్పిన విధంగా అందరూ తిరిగి చెప్పవలను. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిదయే నిదయేర్తినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే సఖాప్తే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాస స్వామినః దివ్య సన్నిధౌ అస్మిన్ దేశే వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ శ్రీనివాస స్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య. భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య, ఇప్పుడు మీ యొక్క పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య, ఇప్పుడు మీ యొక్క భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం, ఇప్పుడు మీ యొక్క కుటుంబ సభ్యుల పేర్లు, మీ యొక్క కోరికలను ప్రార్థనలను స్వామివారికి విన్నవించుకోవాలి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ఇష్ట కామ్యార్థ సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః కరుణాకటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమినీలా సమేతస్య శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు.
सूत्रितं तस्मै समस्तवेदार्थविदे विकनसे नमः श्रीलक्ष्मीवल्लभारम्भां विकनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतकर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुमन्यतां प्राणानागम्याम् अस्यां श्रुतो श्रीबोधाग्नया भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं वसुदेवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमद्कलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमनीलासमेत श्री श्रीनिवासस्वरः प्रीत्यर्थं श्रीवैकान्तभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाणवैवाहिकमहोत्सवकर्माङ्गं सद्योङ्कर्मकर्माङ्गं रक्षाबन्धकर्माङ्गम् औपासनाग्नौ आघारकर्माङ्गं प्रधानहोमकर्माङ्गं राजहोमकर्माङ्गं सर्वोपकरणशुद्ध्यर्थं वृद्ध्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावादनं करिष्ये आदौ विश्वक्सेनाराधनं करिष्ये अदङ्गं करकाराधनं करिष्ये ओं धारा प्रथमान् शेषो सरत्सरित्सु परिपूरितेषु अपविघ्नं प्रतिपादकेश्वरोत्ताकं सुदकं शर्मा इदमापस्यवा श्रुतमा शान्ता शन्तमा शुभा श्रुतमा पूता पुतमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतसाः पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिः ओं एते शतं वरुणये सहस्रं विघ्निया पाशा शता पुरुत्रा विष्णुर्विश्वे देवामृतमृतस्य तरके पाञ्चपदिकमवाहयामि जले वर्णमवाहयामि प्रदेशमवाहयामि रक्तामृतमवाहयामि रजस्पतिमवाहयामि वरुणाग्रमः इदमासनं वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं जगापतिं शृङ्गकेतं सुपुष्परदवाहनं दक्षिणावगमच्छेदोमाग्नेयोगस्मादजामहेत्ता विश्वेशात्तं मेतोऽनुशम्भो वैरन्त्रेण दत्तां प्रैषामदेशोपदानामनादिः यामेशस्तां दरितां ददातु पद्माकारमण्डले ओं शक्तिरमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि तद्दक्षिणे सूत्रवतीमवाहयामि कामेजयामवाहयामि विश्वक्सेनाग्रमः इदमासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुणोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि भव्यसमन्याहं वाचयिष्ये वाच्यतां सुमन्याहं करोमि पुरुष्मात्प्रोक्षितम् अस्तो प्रजापतिप्रगतां प्रगतां भगवान् प्रजापतिः साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वाधीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वाधीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वाधीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि मोहम्मतो देवा अवन्तनागतो विष्णुर्विचक्रमे पृथिव्या सप्तनाभिः इदं विष्णुर्विचक्रमे त्रेधानुदे पदं समो नमस्य वागुं सरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अधाभ्यः चौधर्माणि धारयन् विष्णोः कर्माणि पश्यति गतो पदानि पस्पसे इन्दस्य गज्जस्सखान् तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरगः दिव्यचक्षुरागतं तद्विप्रासो विपण्यभोजाग्रवागं वस्सविन्दते विष्णोर्यत्परमं पदं भद्रं कन्नेभिः सुडिगामदेवा भद्रं पश्येमाक्षभिजत्राः श्रीरङ्गे एतच्चवागं दस्तनोभिर्वशेमदेवगितं गदायुः पदमिन्नशरदो अन्तिदेवागत्वानश्चक्राजरसं तनूनां पुत्रा स्वगतपुत्रा भवन्ति मानो मध्यारिषता गर्गन्तोः अयज्ञान्तरिक्षं मविधर्माता सविता सपुत्रः विश्वे देवादिपतिरामदर्जामदर्तं नक्षत्रण्यैते यावत्सौर्यो गच्छेत् यत्र गण्यं पश्येतदवर्विदत्कारी स्यात् पुण्याय कृते प्राणानागम्याम् अस्यां श्रुतौ श्रीनिवासना वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्मणि पुण्यां भवन्तो ब्रुवन्तो पुण्याङ्कर्मणोऽस्तु पुण्यां भवन्तो ब्रुवन्तो पुण्याङ्कर्मणोऽस्तु पुण्यां भवन्तो ब्रुवन्तो पुण्याङ्कर्मणोऽस्तु स्वस्ति न इन्द्र पुत्रस्वास्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षौरिष्णो प्राणानागम्याम् अस्यां श्रुतौ श्रीनिवासना वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्मणि पुण्यामस्ति भवन्तो ब्रुवन्तो कर्मणे स्वस्ति पुण्यामस्ति भवन्तो ब्रुवन्तो कर्मणे स्वस्ति पुण्यामस्ति भवन्तो ब्रुवन्तो कर्मणे स्वस्ति हरध्यास्महव्ये नमसो मसज्ञा मित्तन्ते मृतदेगन्नो अस्तु अनुराधान विषा वर्तयन्तः पतञ्जलिमुदस्वीराः प्राणानागम्याम् अस्यां श्रुतौ श्रीनिवासना वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्मणि पुण्याहमृत्यं भवन्तो ब्रुवन्तो कर्मर्जितां पुण्याहमृत्यं भवन्तो ब्रुवन्तो कर्मर्जितां पुण्याहमृत्यं भवन्तो ब्रुवन्तो कर्मर्जितां वृत्तिः समृद्धिः पुण्यां समृद्धिः आपो विष्टामय उपस्थानवोढ्ये सातना आपो जनगता जनः
पवमानस्वर्जनः पवित्रविदर्शनिः यः पोतासपनातमां पुनन्तमादेव जनाः पुनन्तमनबोधिगां पुनन्तविश्व आगमः यदवेद पवित्रवत् पवित्रेण पुनागिमां शुक्रेण देवतीत्यद् अग्ने कृत्वा क्रतुः वृणो यत्ते वित्तमक्षुषीम् अग्निवतमन्तरां ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति दैव्याघात् यस्यै भक्वे सर्वो भीतपृष्टाः तया समाद्येषु वयज्ञस्यामदगौर्गीणां वैश्वनरसुर्मा पुनातो पादप्रणेणे शिरोमगो भूः या वा पृथिवीपयसापयोभिः ऋतावरीयज्ञिके मा पुनीतां जगद्भ्यः सवितस्त्रिभिः वरजिष्ठैर्देवुन्नभिः अग्ने दक्षैः पुनाहिमां येन देवापुणतां येनापो दिव्यङ्गतः येन दिव्येण ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी नृत्येति त्रिविसम्प्रतकम्बसं सर्वकं सबूतमश्नाति त्रिदं मातरिष्मणा अवमानीर्यो गत्येति त्रिविसम्प्रतकम्बसं तस्मै सरस्वी दुःखे क्षीरकं सर्पिर्मदोदकम् अवमानी स्वश्चगनी हुतगाकी पयस्वती त्रिविसम्प्रतवर्षः ब्राह्मणे समृतकं विदम् अवमानी दिशन्तनः इमं लोकमदो अमं रामान् समर्थगन्तनः देवैः समावृताः अवमानी स्वश्चगनी हुतगाही कृतश्चितः त्रिविसम्प्रतवर्षः ब्राह्मणे समृतकं विदम् येन देवा पवित्रेण आत्मानं प्रदेशदा येन सहस्रधारेण अवमान्यः पुनन्तमां राजापत्यं पवित्रं यदोद्यामुखं हिरण्मयं तेन ब्रह्मविदोभयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सगमा पुनातो सोमस्वस्यावरुणः समीच्या यमो राजा प्रवरुणाभिः पुनातमां तदवेदामोर्जगन्त्या पुनातो तच्छम्यो रावृणीमहे गातुं विज्ञागा गातुं विज्ञपतगे दैवी शस्त्रस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातभेषजं षण्णो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां दिशेवार्तुजो मात्रगन्तां दक्षिणागां दिशमाषां पितरो मात्रगन्तां पतीच्यां दिशिक्षुषा पशवो मात्रगन्ताम् उदीच्यां दिस्यापवोषतगो वनस्पतगो मात्रगन्ताम् ऊर्ध्वागां यज्ञः संवत्सरो यज्ञपतिर्मार्जगन्ताम् अधोधराधरैर्नागेभ्यो मार्जगन्ताम् ॐ अनोरणीयान् महतो महीगानात्मा गुहागान् निगितो सजन्तो तमकृतं पश्यति वेतशोकोद्धातु प्रसादात् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्ताच्युतः समितः सप्त दिक्पान् सप्त इमे लोका येषु चरन्ति प्राणा गुहासगां निगिताः सप्त सप्त अतः समुद्राग्रेश्च सर्वेऽस्मान् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधघोरसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां मठर्विप्राणां मगिषो मृगाणां सेनो गृध्रा नागस्वधर्वना नागं सोमपवित्रमर्त्येतिरेभन् पुनरागमः विश्वक्सेनागमः पुनः पाद्यं पुनरार्घ्यं प्रणाचिकं समर्पयामि यदा संस्थापयामि सुवनार्थं क्षेमाय पुनरागमनाय च
सुनः वैवाहिकमहोत्सवकर्माङ्गं रक्षाबन्धनपूजां च करिष्ये ॐ शन्नोदत्तां स्वयं प्रग्रे मृतये मृताय ॐ च समवाहयां सहस्रीशमवाहयामि अनन्तमवाहयामि नारदमवाहयामि शेषाग्रमहागिरमासनं शेषाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि शेषाग्रमः पुण्यपुष्पैः पूजयामि शेषाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ॐ दस्तिनो आममेतामस्विना भगस्तु देवैर्नर्मणः स्वस्ति भूषा असुरोधातन स्वस्ति ज्ञावा पृथिवीसु चेतुना स्वस्तये प्रवामहे समं वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वागणं दस्तये स्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्यास्तये वैश्वानरो वसुरग्निस्वस्तये देवा अवन्तर्वस्ते स्तनो रुद्रपात्तं हासः स्वस्ति मित्रा वरुणा स्वस्ति पत्ये रेवती स्वस्ति न इन्द्रश्चाग्निशस्तनो ओदिते कृति स्वस्ति पन्था मनोचरेम सूर्या चन्द्रमसा आजुमा पुनर्दताग्नता जानता सङ्गामेमहि स्वस्तिगानं तार्क्षवर्ष्णे महद्भूतं वायसं देवतानाम् असुरग्नविन्दसखं समत्सो बृहद्य सोणामिवारुहेम अं होम च भाग्नस्यात्रयं मनसा चतार्क्षं कृतवान् शरणं प्रपद्ये सम्भादे शवयन्नो अस्तु शुभगं शुभम्
वैवाकमहोत्सकर्माङ्गमुपासनाग्नौ आघारं करिष्येवं ये तोन्मिन्द्रं स्तमां शुद्धं शुद्धेन साम्ना शुद्धैरुक्तैर्वा वृद्वांसं शुद्ध आशीर्वान्नमत्तो इन्द्रशुद्धो नागैः शुद्धशुद्धाभिरोतिभिः शुद्धोर्गिम्धा आर्या शुद्धमद्भिः सौम्यः मयि देवाद्रुणमागजन्तां मय्याशीरस्तु मयि देवहूतिः देव्या होतारवणिन्दपूर्वेरिष्टास्यामधनुवासवीराः उद्दन्यमानमस्य अमेद्यं मोभात्मानस्सकन्तो शिवानिषन्नो माता पृथिवी तोकसाता तत्सवितर्वरेण्यं देवस्य धीमहि धियो यो न प्रचोदयात् गतप्रतिकतयो निरग्नेर्गतैः समिद्धगतमस्यान्नं गतप्रशस्तासगितोपकण्ठे गतं पिबन् सिगदायक्षिदेवान् अदितेर्मन्यस्मान् उदितेर्मन्यस्मान् सरस्तेर्मन्यस्मान् देवसवितप्रसवा तत्सवितर्वरेण्यं देवस्य धीमहि धियो यो न प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्तादीमनस्सृतोमेन आवहान् तपुज्ञापमास्तविष्टान् ओं ब्रह्मा नमवाहयामि प्रजापतिमवाहयामि हिरण्यकर्मवाहयामि पितामहवाहयामि ब्रह्मणे नमः इदमासरं सोमो भेनकं सोमो अर्वन्तमासकं सोमो भेरं कर्मण्यं दधातो साधान्यं तत्रं ददास्मै ओं सोमवाहयामि विज्ञानमवाहयामि इन्दमवाहयामि चन्द्रमवाहयामि सोमाग्रमः इदमासनं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुणोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्तन्नागस्तपृष्टेजमानो अस्तु सप्तर्हीनागं सुकृतां यत्र लोकस्तत्रयमभिगमान् च देहि ॐ प्रणय पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वायुपूते स्तो विष्णोर्मनसा पूते स्तो यज्ञस्य पावने स्तः दिवे त्वा अन्तरिक्षागत्वा दिव्यैत्वा कोषागत्वा आदित्यव्यञ्जनमसि पूर्णां वसन्त्वास्तृणामि पाठस्थं देवेभ्यः विष्णवे नमः विष्णोस्तूपोऽसि इति प्राच्यां दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि पश्चिमतो विष्णोस्तूपोऽसि परिस्तरणकूर्चेषु ॐ विष्णुमवाहयां महाविष्णुमवाहयामि विष्णुमवाहयां व्यापिनारायणमवाहयामि घृतासि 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 तारणासि वनस्पत्यो देवेभ्यः शुन्दस्व ब्रह्मण्णपप्रणेष्यामि समानवाचं यच्छ सोमापप्रणेष्यामि समानवाचं यच्छ प्रणयज्ञं देवतावर्धयत्तं नागस्तविष्टेजमानोऽस्तु सप्तविधीनागं तपस्तात्रेणमाञ्चदेहि ॐ प्रणयत्सवप्रणयत्तापो देवे संसादिगन्तरः संविषन्तां विषपात्तान् देवविद्यागैः दक्षिणप्रणतो ब्राह्मण तीर्थेन प्रजातमवाहयां ब्रह्माणमवाहयामि इन्द्रमवाहयाम् अग्निमवाहयां सोममवाहयामि अग्निमवाहयां सोममवाहयाम् अग्निसोमनवाहयां ब्रह्माणमवाहयामि इन्द्रमवाहयां वसुनवाहयां मरुतमवाहयां रुद्राणवाहयामि अपौपस्पृश्य ओं श्रीविष्णुमवाहयां बृहस्पतिमवाहयां मित्रमवाहयां वरुणमवाहयामि आदित्यानवाहयामि अश्विनमवाहयामि पूषणमवाहयामि तक्षमवाहयामि सोमवाहयामि औपासनिस्मान् देवान् सर्वदेवान् आवाहयामि आज्यपात्रे ओं प्रजापतिष्णुरूपामि इन्द्राविष्णुरूपामि अग्नेष्णुरूपामि सोमाविष्णुरूपामि अग्निसोमाभ्योष्णुरूपामि ब्रह्मणेष्णुरूपामि रुद्राविष्णुरूपामि वसुभ्योष्णुरूपामि मरुद्भ्योष्णुरूपामि रुद्रेभ्योष्णुरूपामि अपौपस्पृश्य ओं बृहस्पतिष्णुरूपामि मित्राविष्णुरूपामि वरुणाविष्णुरूपामि आदित्येभ्योष्णुरूपामि अश्वभ्यां पूष्णे नक्षत्रे सोमाविष्णुरूपामि औपासंज्ञा विश्वेभ्यो देवेभ्यो सर्वदेवेभ्योष्णुरूपामि आज्यं त्रिप्रतिश्रयामि चिरं त्रिप्रतिश्रयामि अग्ने ज्योतिरसे समदसमिदस्माः अमृतमसवार नमसे अन्तरकं वक्षो अन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्ट अरातयः चित्रे स्थापना तच्छिद्रेण पवित्रेण सूर्यस्य तस्मै विस्मः वाक्पति स्थापना तच्छिद्रेण पवित्रेण सूर्यस्य तस्मै विस्मः देवस्थाने स्थापना तच्छिद्रेण पवित्रेण सूर्यस्य तस्मै विस्मः कलसम्पूर्णा वा सवितो गृहीत्वा मूलाग्राभ्याङ्कितज्ञस्पर्शयित्वा अभ्यक्ष अक्षता आद्य तिरुभिः तिरुवे अध्यक्षका देनवस्तन्तो इन्द्राग्रमः अग्ने नमः यमाग्रमः नृतये नमः वरुणाग्रमः वायुवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः मुदवहाय नमः गुदाश्रये नमः कृष्णवर्तने नमः देवमुखाय नमः वैश्वानराय नमः सुदीप्माय नमः अग्निपुरुषाय नमः अदिरमन्यस्व सहस्रमन्यस्व देवसविदप्रसवा ॐ अगन्तहित्म आत्मजवेदस्तेनेत्यस्सवर्तसुदेर्तवर्तगजास्मा वर्तगा पशुभिर्ब्रह्मवत्सेनान्नाद्येन समेत यस्माः
वायुव्याधाग्नेय अन्तं प्रजापतये स्वाहा नैऋत्यादिशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपौपस्तुत्या ओम श्री विष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा हस्तभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षे सोमाय स्वाहा औपासनिज्ञाय स्वाहा स्वेभ्यो देवेभ्य स्वाहा स्वदेवेभ्य स्वाहा द्रव्याभिगार्गाचलं सावित्र्या गृहीत्वा जुह्वा व्यावतीर्जुहोति ओम भू स्वाहा ओम भव स्वाहा ओम शिव स्वाहा ओम भूर्भुव स्व स्वाहा अवते नमः गुस्तान देवसवित प्रासादीः प्राणानागम्याम् अस्यां श्रुतौ श्रीनिवासना वैवाहिकमहोत्सकर्माङ्गोपासनाग्नौ आकारान्ते सौरभप्रायश्चित्तार्थम् अतः विष्णोत्तरघोष्ये अवतिरमुन्यस्मा सहस्रमुन्यस्मा देवसवित प्रसमान् ओम अतो देवा अवन्तनागता विष्णुविचक्रमे पृथिव्या सतता स्वाहा इदं विष्णुविचक्रमे त्रेधानुदे पदं समूढमस्य वाकं सुरे स्वाहा त्रीणि वधाचक्रमे विष्णुर्गोपा अजाभ्यघां तो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यति गतो अवतानि पश्पदे इन्द्रस्य गज्जस्सगा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः देवयक्षरायुधग् स्वाहा तद्यप्रासो पञ्चमो जाग्रवाकं वत्सविन्दते विष्णोर्यत्तरं पदग् स्वाहा ओम भू स्वाहा ओम भुव स्वाहा ओम शिव स्वाहा ओम भूर्भुव स्व स्वाहा अवतेर्नमग्रस्ता देवसवित प्रासादीः కళ్యాణ
तना यमान् तमिन्द्रमेत्वः सुपुत्रागं सुभगाङ्कुरो तथा आस्यान् पुत्रानादेहि पतिमेकादशं कृति अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या प्रमतिशक्त्याभ्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममानानाम् अनेककोटिब्रह्माण्डानाम् एकतमे पृथिव्यप्तेज वायुराकाशमदहङ्कार व्यक्ताव्यक्तसप्तावरणीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिस्त्रीवराह कूर्मानन्ताष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्धभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अधोभागे महानालाग्यमानस्य पणिराजश्रेणस्य सहस्रपनामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जनपुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दन्ती शुण्डाद्दण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजिते इन्द्राग्नीयमणिरितवर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकाचलवलिते लवणे क्षुदिक्षिरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुसक्रौञ्जशाखसाल्मली पुष्कराख्य सप्तद्वीपद्वीपिते महेन्द्रमलय विन्ध्यपारियात्राख्य सप्तकुलपर्वत विराजिते भारत किं पुरुष हरीलावतभद्राश्वकेतुमाल हिरण्यकरुणकगुरुवर्षाख्यनौ वर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकपस्ति पुन्नागन्धर्व सौम्यवर्णभरताख्यनवखण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50 कोटियोजनविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ती कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराहक्षेत्रे वेङ्कटाचले सकलदेवतासन्निधौ अनेकजन्मसु इगजन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहस्य प्रकाशे च आवृत्त अनावृत्त महापातक समुदक्षगार्धं दशपूर्वेषां दशापरेषां मध्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलधामादपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरलोके निवासित्यर्थं द्विगुणीकृता अग्निष्टोमतिरात्राप्तोर्यामशान्तमन वाजपेय पुण्डरीकाश्वमेधादि हितकृतो पुण्यपरावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीविकणो मुनीन्द्रमतानुसारिभिः भृग्वादिर्मन्वादिप्रतिष्ठाद्भिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराण इतिहासप्रतिपादकन्यादानकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शनपाञ्चजन्यकौमोदकेरन्दकशार्ङ्गादि दिव्यपञ्चायोदरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकासुगवच्छास्त्रोक्तमार्गेण आङ्गे सभारगस्पत्य भारद्वाजत्रगार्षयप्रवरान्वित भारद्वासगोत्रोद्भवस्य पञ्चव्यूहविभेदेन प्रवर्तमानस्य परतत्त्वव्यूह अन्तर्यामी अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गे सभारगस्पत्य भारद्वाजत्रगार्षयप्रवरान्वित भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थलकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गे सभारगस्पत्य भारद्वाजत्रगार्षयप्रवरान्वित भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमनिगणविजृम्भित
पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राग आङ्गे सभारगस्पत्य भारद्वाजत्रगाऋषयप्रवरान्वित भारद्वासगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहारकेयूरदिव्याभरणभूषिताय श्रीवत्साङ्कितवक्षस्काय दिव्यकौस्तुभालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्योशोभिताय प्रपन्नपारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्याद्भुतनित्ययौवनस्वभावलावण्य तेजोरत्नाकराय सकलशाखाध्यायिनो अखिललोकपवित्रगोत्राग शृणुनक्षत्रे मकररासौ जाताग श्रीश्रीनिवासस्वामी परब्रह्मणे वराय उरुग्यजस्संसदवेदात्यागिनीं भार्गवच्छमन आप्तमान और्वेदलपञ्चारुषयप्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं भ्रातॄणां सुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्त्रनिवासिनीम् आनन्दगुणात्मिकां मूलप्रकृतिरूपाम् उत्तरफल्गुनी नक्षत्रे कन्यारासौ जातां प्रगोः सङ्कल्पधनगां श्रीदेवी नाम्निमान् कन्यां वृणीमहे दास्यामि उरुग्रसमवेधाज्ञागिनीं काश्यपावत्सारणैत्रवत्रगाऋषयप्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गे रवती नक्षत्रे मीनरासौ जातां कश्यपप्रजापतेः सङ्कल्पधनकां भूदेवी नाम्निमां कन्यां प्रणीमहे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामष्टवेतव्यं ब्रह्मलोकजगीषया कन्यां सलङ्कृतां साध्वीं श्रीलागसमेधसे प्रगतोऽहं प्रगच्छामि धर्मकामार्थसिद्धये विश्वम्बराः सर्वभूता साक्षिणः सर्वदेवताम् इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तोऽस्तु।
प्रजापतिः सोमकं राजानमसृजताम् तन्त्रगो वेदान्वसृज्यन्ताम् तान् हस्ते कुरुताम् अतः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिः सोमकं राजानमसृजताम् तन्त्रगो वेदान्वसृज्यन्ताम् तान् हस्ते कुरुताम् अतः सीता सावित्री हरण्यै नमः माङ्गल्यधारणं करोमि माङ्गल्यधारणमुहूर्तः सुमुहूर्तोऽस्तु। होमं करिष्ये अग्निर्मन्यस्वा स्वस्तिर्मन्यस्वा देवसवितप्रसवान् मोम अग्निरैतप्रथमो देवता नागं सोऽस्य प्रजां नयतमृत्युपाशात् तदयगुं राजावृतामिदेग्स्त्रे पौत्तमग्नरोधात् स्वाहा यामग्निस्त्रागतां गार्गपत्यप्रजामस्यै निदीर्घमायुः असोऽन्योपस्तादेवतामस्तु माता पौत्तमनुप्रभुत्युदाक स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शवस्वाहा ओं भूर्भुवस्वस्वाहा हृदयनमग्स्तादेनमग्स्तादवसरमग्स्ता देवतवितप्रासाभिः प्राणानागम्या अस्यां कृतौ श्रीनाथपुनः वैवाहिकमहोत्सकर्माङ्गम् औपासनाग्नौलाय होमं करिष्ये हृदयमन्यस्वा मधुरमन्यस्वा सहस्रमन्यस्वा देवसवितप्रसवा हिमान् लाजानामित्यपि कार्या
इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरणमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनान् तदग्नेरणुमन्यताम् इयन्नार्यवभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनान् तदग्नेरणुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा ओम भू स्वाहा ओम भुव स्वाहा ओम शिव स्वाहा ओम भूर्भुवस्सुवः स्वाहा अवतेनमग्रस्तादेव सवितप्रासावीः प्राणानागम्या अस्यां श्रुतौ श्रीनिवासनाविवाकमोत्सकर्माङ्गम् औपासनाग्नौ राजहोमान्ते प्रायश्चित्तादम् अतिर्विष्णौतिर्घोष्ये अतिर्मुन्यस्वा नविमुन्यस्वा सहस्रमुन्यस्वा देवसवितप्रसवा ओम अतो देवा अवन्तनोगतो विष्णुविचक्रमे पृथिव्या सकृता विस्वाहा इदं विष्णुविचक्रमे त्रेधानुदे पदं समूढमस्य वागुंसरे स्वाहा त्रीणि पदाचक्रमे विष्णुर्गोपा अधाभ्यः स्वधर्मानुधारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो अवतानि पस्पसे इन्द्रस्य गज्जस्सका स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः देवचक्षरागतग्स्वाहा तद्विप्रासौ पञ्चभोजाग्रवाहं वत्सविन्दते विष्णोर्यत्परमं पदग्स्वाहा ओम भू स्वाहा ओम भुव स्वाहा ओम भुव स्वाहा ओम भूर्भुवस्सुवः स्वाहा अवतेनमग्रस्तादेव सवितप्रासावीः प्राणानागम्या अस्यां श्रुतौ श्रीनिवासनाविवाकमोत्सकर्माङ्गम् औपासनाग्नौ कर्मसात् पुण्यार्थवृष्टान्तहोमं करिष्ये अवतिर्मुन्यस्वा नविर्मुन्यस्वा सहस्रमुन्यस्वा देवसवितप्रसवा ओम इदस्य कर्मणोत्रे च मद्वानि महाकर्म अग्नये स्वाहा अग्नये नाथाय स्वाहा अग्नयेन्नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रवाष्टकं सर्वत्रवाष्टं देवमोष्मै स्वाहा अग्नये सुकृते स्वाहा वास्तुपदे नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दाभूतग्निसत्पुनराः जलवेदा विचर्षणि स्वाहा पुनर्दक्षिणात् पुनरन्दरो बृहस्पतिः पुनर्वे अश्रां चक्षुरात् तमक्षो स्वाहा इष्टेभ्य स्वाहा पुनर्निष्टेभ्य स्वाहा बेहं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा गौराद्यै स्वाहा देवीभ्य स्वाहा तनोभ्य स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा ओम येनो औषधिमहि स्वाहा समितसी तेजो तेजो मयि देहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्य में पाग स्वाहा सोमय में पाग स्वाहा वायोर्धीमहि प्राणान् में पाग स्वाहा ब्रह्मणो धीमहि बुद्धिं में पाग स्वाहा ओम सप्तते अग्ने समितः सप्तजग्मा सप्तऋषयः सप्तधाम प्रगानि सप्तहोत्रा सुधात्मा गिजन्ति सप्तयो नीरा प्रणस्वा गदेन स्वाहा अग्निर्भक्तग् स्वाहा वेदर्भक्तग् स्वाहा योर्भक्तग् स्वाहा पृथिवीर्भक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदर्जीर्णग् स्वाहा योर्जीर्णग् स्वाहा पृथिवीजीर्णग् स्वाहा सप्तमे अग्ने समितः सप्तजग्मा सप्तऋषयः सप्तधाम प्रगानि सप्तहोत्रा सुधात्मा गच्छन्ति सप्तयो नीरा प्रणस्वा तेन स्वाहा सुदान विद्वान नक्षत्रेण पूर्णमागतिञ्जुहोमनसा प्रजापतये स्वाहा आच्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृप्यतो वेदस्तृप्यतो द्यौस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम् अवतेनमग्रस्तादेव सवितप्रासामि दक्षिणोत्तरदावायतान् देवताभ्यो नमः यथा सकम्भा समतिष्ठापयाम स्मरार्थं क्षेमाय पुनरागमनाय च पवित्रं मे भूयाः पूर्णवसि पूर्णं मे भूया सुसं मे भूया अक्षतमक्षत्ये जुहोमि अक्षतो मे क्षेष्टाः प्राच्यां दक्षिणायाम् उदीच्यां
प्रतीच्याम् ऊर्ध्वायाम् अधरायाम् माध्यगन्ताम् पश्चिमतः परिद्योपनगाम् दक्षिणतः परिद्योपनगाम् उत्तरतः परिद्योपनगाम् पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वान् प्रसमोह्य गन्धिं विसृज्य अद्विप्रोक्ष्य आप्यागन्ताम् इति जुहोति आप्यागन्तामापवोषधयो मृतां वृषदगच्छवं गच्छतो नो वृष्टिमेरहि स्वाहा सुद्यन्तां देवसदनकं सुद्यन्तां देवसदनं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमाकृतयोर्भूतिः आदित्यः सोमो नमः त्रगाकुशं जपदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं दीर्घायुत्वागा फलागा सतागा पदन्तवर्चसे त्रगाकुशम् भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् आग्निमाकृतयोर्भूतिः आदित्यः सोमो नमः त्रगायुषं जपदग्ने कश्यपस्य त्रगायुषं यद्देवानां त्रगायुषं तन्मे अस्तु त्रगायुषं दीर्घायुत्वागा फलागा मतागा दन्तवत्तसे त्रगायुषं आपोविष्ठामयोपवस्थानमूर्जेदसातना महेरणाय चक्षसे योपस्य नमोरवस्तस्य पादयते हनः सुतीरिव मातरः तस्मा अरङ्गमावभोग्यस्य क्षगागजन्मः आपो जनयता जनः वर्चस्तेनाहं वर्चस्वी भूयासं यत्ते अग्ने हरस्तेनाहं हरस्वी भूयासं मयि मेधां मयि प्रजां मयि अग्निस्तु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु मन्त्रहीनं क्रियाहीनं भक्तिहीनं मथासनां यद्गन्धमयादेव परिपूर्णं तदस्तरे फलचित्तनिषाणि होमकर्मात्मकानि वै यानि तेषामशेषेण कृष्णान् स्मरणं परं कागेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि सकलं परस्मै नारायणाय समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः पुनः पाद्यं पुनरग्यं पुनराचिमं समर्पयामि यदा सकमदा समधिष्ठापयामि समनार्थं क्षेमाय पुनरागमनाय च अग्नये नमः गुणोपहारं समर्पयामि अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः आदित्योपगच्छ तत्स ब्रह्मार्पणमस्तु सर्वं श्री श्रीभूमिनीला समेत श्री श्रीनिवासार्पणमस्तु
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టే పెండ్లి కూతురు. గట్టిగా నమో